ओम नमो भगवते वासुदेवाय। दशमस्कंधः अथाष्टमोऽध्यायः। श्रीशुक उवाच। गर्गः पुरोहितो राजन् यदूनां सुमहातपाः व्रजं जगामनन्दस्य वसुदेव प्रचोदितः। तं दृष्ट्वा परमप्रीतः प्रत्युत्थाय कृताञ्जलिः। आनर्चाधोक्षजधिया प्रणिपातपुरःसरं सुपविष्टं कृतातिथ्यं गिरासूनृतया मुनिं नन्दयित्वा ब्रवीद् ब्रह्मन् पूर्णस्य करवामकिं महद्विचलनं नृणां गृहिणां दीनचेतसां निःश्रेयसाय भगवन् कल्पते नान्यथा क्वचित्। ज्योतिषामयनं साक्षात् यत्तज्ज्ञानमतीन्द्रियं प्रणीतं भवता येन पुमान् वेदपरावरं त्वं हि ब्रह्मविदां श्रेष्ठः संस्कारान् कर्तुमर्हसि। बालयोरनयोर्नृणां जन्मना ब्राह्मणो गुरुः। गर्ग उवाच। यदूनामहमाचार्यः ख्यातश्च भुवि सर्वतः सुतं मया संस्कृतं ते मन्यते देवकी सुतं। कंसः पापमतिः सख्यं तव चानकदुन्दुभेः। देवक्या अष्टमो गर्भो न स्त्री भवितुमर्हति। इति संचिन्तयन् श्रुत्वा देवक्या दारिका वचः। अपि हन्ता गता शङ्कस्तर्हि तन्नो नयो भवेत्। नन्द उवाच। अलक्षितोऽस्मिन् रहसि मामकैरपि गोव्रजे। कुरुद्विचाति संस्कारं स्वस्ति वाचनपूर्वकं। श्रीशुक उवाच। एवं सम्प्रार्थितो विप्रः स्वचिकीर्षितमेव तत् चकारनामकरणं गूढो रहसि बालयोः। गर्ग उवाच। अयं हि रोहिणी पुत्रो रमयन् सुहृदो गुणैः। आख्यास्यते राम इति बलाधिक्याद् बलं विदुः। यदूनाम पृथग्भावात् सङ्कर्षणमुसन्त्युत। आसन् वर्णास्त्रयो ह्यस्य गृह्णतोऽनुयुगं तनूः। शुक्लो रक्तस्तथा पीत इदानीं कृष्णतां गतः। प्रागयं वसुदेवस्य क्वचिज्जातस्तवात्मजः। वासुदेव इति श्रीमा नभिज्ञाः सम्प्रचक्षते। बहूनि सन्ति नामानि रूपाणि च सुतस्य ते। गुणकर्मानुरूपाणि तान्यहं वेद नो जनाः। एष वः श्रेय आधास्यत् गोपगोकुलनन्दनः। अनेन सर्वदुर्गाणि यूयमञ्जस्तरिष्यथ। पुराणेन व्रजपते साधवो दस्युपीडिताः। अराजके रक्ष्यमाणा जिज्ञुर्दस्यून् समेधिताः। य एतस्मिन् महाभागाः प्रीतिं कुर्वन्ति मानवाः। नारयोऽभिभवन्ते तान् विष्णुपक्षानि वासुराः। तस्मान्नन्दात्मजोऽयं ते नारायणसमो गुणैः। श्रिया कीर्त्यानुभावेन गोपायस्वसमाहितः। इत्यात्मानं समादिश्य गर्गे च स्वगृहं गते।
नन्दः प्रमुदितो मेने आत्मानं पूर्णमाशिषाम्। कालेन व्रजताल्पेन गोकुले रामकेशवौ जानुभ्यां सह पाणिभ्यां रिङ्गमाणौ विजहरतुः। तावङ्घ्रियुग्ममनुकृष्य सरीसृपन्तौ घोषाप्रघोषरुचिरं व्रजकर्दमेषु। तन्नादहृष्टमनसावनुसृत्य लोकं मुग्धा प्रभीतवदुपेयतुरन्ति मात्रोः। तन्मातरौ निजसुतौ घृणयाश्नुवन्त्यौ पङ्कागरागरुचिरावुपगुह्य दुर्भ्यां दत्त्वा स्तनं प्रपिबतो स्म मुखं निरीक्ष्य मुग्धास्मिताल्पदशनं ययतुः प्रमोदम्। यर्ह्यङ्गनादर्शनीयकुमारलीला वन्तर्व्रजे तदबलाः प्रगृहीतपुच्छैः। वत्सैरितस्तत उभावनुकृष्यमाणौ प्रेक्षन्त्यवूज्झितगृहा जहृषुर्हसन्त्यः। शृङ्गङ्गृदंष्ट्यसि जलद्विजकण्टकेभ्यः क्रीडावरावति चलौ स्वसुतौ निषेद्धुं। गृह्याणि कर्तुमपि यत्र न तज्जनन्यौ सेकात आपतुरलं मनसो नवस्थां। काले नाल्पेन राजरसे रामः कृष्णश्च गोकुले अघृष्टजानुभिः पद्भिर्विचक्रमतुरञ्जसा। ततस्तु भगवान् कृष्णो वयस्यैर्व्रजबालकैः सह रामो व्रजस्त्रीणां चिक्रीडे जनयन्मुदां। कृष्णस्य गोप्यो रुचिरं वीक्ष्य कौमारचापलं शृण्वत्याः किल तन्मातु ऋतिहोचुः समागताः। वत्सान्मुञ्चन् क्वचिदसमये क्रोशसञ्जातः सः स्तेयं स्वाद्वत्यथ दधिपयः कल्पितैः स्तेययोगैः। मर्कान् भोक्ष्यन् विभजति सचेन् नातिभाण्डं भिन्नन्ति द्रव्यालाभे स गृहकुपितो यात्युपक्रोश्यतो कान्। हस्तग्राह्यो रचयति विधिं पीठकोलूखलाद्यैश्छिद्रं ह्यन्तर्निहितवयुनः शिक्यभाण्डेषु तद्वित्। ध्वान्तागारे धृतमणिगणं स्वाङ्गमर्थप्रदीपं काले गोप्यो यर्हि गृहकृत्येषु सुव्यग्रचित्ताः। एवं धार्ष्ट्यान्युसति कुरुते
मेहनादि निवास्तव स्तेयोपायैर्विरचित कृतिः सुप्रतीको यथास्ते इत्थं स्त्रीभिः सभयनयनस् श्रीमुखालोकिनीभिर्व्याख्यातार्था प्रहसितमुखे नह्युपालब्धुमैच्छत्। एकदा क्रीडमानास्ते रामाद्या गोपदारकाः कृष्णो मृदं भक्षितवा नितिमात्रेण वेदयन् सा गृहीत्वा करे कृष्ण मुपालभ्य हितैषिणी यशोदा भय संभ्रांत प्रेक्षणाक्षमभासत। कस्मान् मृदमदान्तात्मन् भवान् भक्षितवान् रहः वदन्ति ताव काहेते कुमारास्ते ग्रजोप्ययम्। श्रीकृष्ण उवाच नाहं भक्षितवानम्ब सर्वे मिथ्याभिशंसिनः यदि सत्यगिरस्तर्हि समक्षं पश्य मे मुखम्। यद्येवं तर्हि व्यादेहीत्युक्तः स भगवान् हरिः व्यादत्ताव्याहतैश्वर्यः क्रीडामनुजबालकः सा तत्र ददृशे विश्वं जगत्स्थास्नुचखं दिशः सादृद्वीपाब्धिभूगोलं सवायवग्नीन्दुतारकम् ज्योतिश्चक्रं जलं तेजो नभस्वान्वियदेव च वैकारिकाणीन्द्रियाणि मनोमात्रा गुणास्त्रयः। एतद्विचित्रं सहजीवकाल स्वभावकर्माशयलिङ्गभेदं सूनोस्तनौ वीक्ष्य विदारितास्ये व्रजं सहात्मानमवापशङ्कां किं स्वप्न एतदुतदेव माया किं वा मदीयो बत बुद्धिमोह अथो अमुष्यैव ममार्भकस्य यः कश्चन उत्पत्तिक आत्मयोगः। अथो यथावन्न वितर्कगोचरं चेतो मनः कर्मवचोभिरञ्जसा यदाश्रयं येन यतः प्रतीयते सुदुर्विभाव्यं प्रणतास्मि तत्पदम्। अहं ममासौ पतिरेशमे सुतो व्रजेश्वरस्याखिलवेत्तपासति गोप्याश्च गोपाः सह गोधनाश्च मे यन्माययेत्थं कुमतिः स मे गतिः। इत्थं विदिततत्त्वायां गोपिकायां स ईश्वरः वैष्णवीं व्यतनोन्मायां पुत्रस्नेहमयीं विभुः। सद्यो नष्टस्मृतिर्गोपी सारोप्यारोहमात्मजं प्रवृद्धस्नेहकलिल हृदयासीद् यथा पुरा। त्रय्या चोपनिषद्भिश्च साङ्ख्ययोगैश्च सात्वतैः उपगीयमानमाहात्म्यं हरिं सामन्यतात्मजं। राजोवाच नन्दः किमकरोत् ब्रह्मन् श्रेय एवं महोदयं यशोदा च महाभागा पपौ यस्याः स्तनं हरिः। पितरौ नान्वविन्देतां कृष्णोदारार्भके हितं
गायन्त्यद्यापि कवयो यल्लोकसमलापहम्। श्रीशुक उवाच द्रोणो वसूनां प्रवरो धरया सह भार्यया करिष्यमान आदेशान् ब्रह्मणस्तमुवाचः। जातर्यो नौ महादेवे भुवि विश्वेश्वरे हरौ भक्तिः स्यात् परमालोके ययाञ्जो दुर्गतिं तरेत्। अस्त्वित्युक्तः स भगवान् व्रजे द्रोणो महायशाः। जज्ञे नन्द इति ख्यातो यशोदासाधरा भवत्। ततो भक्तिर्भगवति पुत्री भूते जनार्दने दम्पत्योर्नितरामासीत् गोपगोपीषु भारत। कृष्णो ब्रह्मण आदेशं सत्यं कर्तुं व्रजे विभुः। सह रामो वसंश्चक्रे तेषां प्रीतिं स्वलीलया। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे विश्वरूपदर्शनेष्टमोऽध्यायः। श्रीकृष्णार्पणमस्तु।